भगवान आदि शंकराचार्य अपनी प्रतिभा और वैदिक ज्ञान के लिए समूचे संसार में अत्यंत प्रसिद्ध हुए हैं। वे थे ही भगवान शंकर के अवतार, इसीलिए विद्वानों द्वारा कहा जाता है शंकरो शंकरः साक्षात। उनको साक्षात शिव जी का ही अवतार माना जाता है। उन्होंने अनेक लंबे लंबे स्तोत्र और छोटे छोटे स्तोत्रों की रचना की है। उन्हीं में से एक है भवान्यष्टकम। माता जगज्जननी माँ भवानी की स्तुति करते हुए उन्होंने इस स्तोत्र की रचना की है। उसी का आज सस्वर पाठ आप लोगों को मेरे द्वारा सुनने को मिलेगा। न तातो न माता न बंधुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न वेद्या न वृत्तिर्ममैव गतिस्त्वं गतिस्त्वं त्वमेका भवानी भवाब्धावपारे महादुःख भीरु प्रपात प्रकामी प्रलोभी प्रमत्ता कुसंसार पास प्रबद्धा सदाहं गतेस्त्वं गतेस्त्वं त्वमेका भवानी। न जानामि दानं न च ध्यानयोगं न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगं गतेस्त्वं गतेस्त्वं त्वमेका भवानी। न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर् गतेस्त्वं गतेस्त्वं त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुदृष्टि कुवाक्य प्रबन्धः सदाहं गतेस्त्वं गतेस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतेस्त्वं गतेस्त्वं त्वमेका भवानी। विवादे विषादे प्रमोदे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतेस्त्वं गतेस्त्वं त्वमेका भवानी। अनाथो दरिद्रो जरारोगयोक्तो महाक्षीणदीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्टः प्रनष्टः सदाहं गतेस्त्वं गतेस्त्वं त्वमेका भवानी। गतेस्त्वं गतेस्त्वं त्वमेका भवानी। गतेस्त्वं गतेस्त्वं त्वमेका भवानी।